वृक्षोदभिल्वः तस्य फलानि तपसा न दन्तुमाजास्तराजास्तलक्ष्मीः उभयतु मां देवजगत्कीर्तिश्रमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुक्तिं ददातु मे शुक्लमासां मलां ज्येष्ठां लक्ष्मी नाथजाम्यः अभूतिमसमर्थ्यं च समपान्निर्नुगमेग्रहाय गन्धत्वरान्तराधजाम्येजपुष्टाङ्गरिषिणी ईश्वरेकं सर्वभूतानां तामिह पद्मजे श्रेयो मनसक्काममाकोदिं मानस्पत्यमसीमहि शूरां रोपमन्नस्य मयिश्रे सृजनायवः कर्धमेन प्रजाभूतामयि सम्भव कर्धमा श्रियं मातजने कुले मातरं पद्ममालिने आपस्मजन्तु स्निग्धानि दिक्तेतव समे गृहे नितदेवीं मातरं श्रियं मातजने कुले आद्रां पुष्करिणीं पुष्टिम् आद्राय्यकरिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आद्रां
तां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममामः तामहावह जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं